आचार्य द्वितीय खंड साहित्य विभाग तृतीय प्रश्न पत्रे व्याकरण दोष प्रकरणम दिनांक 20/8/2020 सप्तमोल्लास है। अहम डॉक्टर सीताराम शर्मा प्राचार्य विभागाध्यक्ष है, राजकीय धुलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर। लक्षण ग्रंथ कार परंपरायां मम्मटाचार्यस्य स्थानं प्रसिद्धं वर्तते। तस्य काव्यप्रकाश ग्रंथि काव्यस्य लक्षणं निगदितम्। आचार्य द्वितीय खंड के छात्रों के लिए ये आज का जो प्रश्न पत्र का काव्य प्रकाश का दोष प्रकरण है, उस पर मैं अपने विवेचन को प्रस्तुत कर रहा हूँ। सभी छात्र इसको सुने और अपने उपयोग में ले। आचार्य मम्मटानुसारेण काव्य लक्षणं कृतं तद्दोषो शब्दार्थौ सगुणावनलंकृति पुनः क्वापि। अत्र परिभाषायां तद्दोषो इति पदस्य अर्थ है तत् अदोषो, अर्थात शब्दार्थो अदोषो भवेत्, सगुणो भवेत्, कदाचित् अनलंकृति अपि भवेत्, तदापि न कापि बाधा वर्तते काव्ये। शब्दार्थो अदोषो इति परिभाषायां रसापकर्षकाः दोषाः, अर्थात ये रसस्य अपकर्षकाः भवन्ति ते दोषाः। यतो हि काव्यस्य आत्मा रस है, अतः दोषाणां निरूपणं सप्तमोल्लासे कथितं दोषाणां सामान्ये विशेषलक्षणं च आचार्येण विवेचितम्। सर्वप्रथमम् आचार्य मम्मटानुसारं रसादिदोषाणां सामान्यलक्षणं कृतं। मुख्यार्थ हतिर्दोषो रसश्च मुख्यस्तदाश्रयात् वाच्य उभयोपयोगिनः स्युः शब्दाद्यास् तेन तेष्वपि। अर्थात दोषाणां सामान्य लक्षणे कथितं मुख्यार्थस्य अपकर्षः येन भवति। अपकर्ष इति हासः, उत्कर्षस्य अपवादः अपकर्षः, स एव दोषः। मुख्यार्थस्य अभिप्रायः रस है, न तो वाच्यार्थ है। यतो हि रस एव काव्यस्य आत्मा, अतएव रसस्य अपकर्षकाः दोषाः भवन्ति। किन्तु रसस्य आश्रयवशात् वाच्यार्थो अपि मुख्यार्थः कथ्यते। रसेन सह चमत्कारी वाच्यस्य अपकर्षको अपि दोषः स अर्थदोषे गण्यते। शब्दादिनः रसवाच्यार्थयोः बोधने अपकारवशात् तत्रापि दोषः स्थितः स च पददोष इति उच्यते। कारिकायाम् अत्र हतिपदस्य अर्थः अपकर्षः न तो विनाशः। हति शब्दस्य एकः अपर अर्थः विनाशः इति उच्यते, किन्तु अत्र तु हतिपदस्य अर्थः अपकर्ष इत्यर्थे। विशेषलक्षणम् उच्यते कविना। दुष्टं पदं श्रुतिकटुच्युत संस्कृत्य प्रयुक्त समर्थं निहितार्थम अनुचितार्थम निरर्थकम अवाचकम त्रिधा अश्लीलम संदिग्धम अप्रतीतम ग्राम्यम न्यायार्थम अत भवेत क्लिष्टम अविमृष्ट विधेयांशम विरुद्धमतिकृत समासगतमेव। पदगत समासगतौ दोषौ इति त्रयोदश दोषाः तु पदगत समासगत वर्तन्ते। प्रथमं क्रमानुसारेण श्रुतिकटुदोष है, दुष्टम इत्यर्थ है, च्युत संस्कार है, अप्रयुक्त है, असमर्थ है, निहितार्थ है, अनुचितार्थ है, निरर्थक है, अवाचक है, त्रिधा अश्लीलम, संदिग्ध है, अप्रतीत है, ग्राम्य है, नियार्थ है। अपरे त्रय दोषाः केवलं समासगताः दोषाः वर्तन्ते। क्लिष्ट है, अविमृष्ट विधेयांश है, विरुद्ध मतिकृत है। अनेन प्रकारेण सोदाहरणं कतिपय दोषाणां विवेचनम् अत्र कृतं मया। श्रुतिकटु परुषवर्णं दुष्टं यथा, यत्र कर्णेषु
श्रवणे दुःश्रवत्वं वा कर्णकटु परस्वर्णानां प्रयोगं यत्र क्रियते तदा श्रुतिकटुदोषः। यथा आलिङ्गितः स तन्वङ्ग्या कार्तार्थ्यं लभते कथा। अत्र कार्तार्थ्यं पदस्य उच्चारणे अतीव क्लिष्ट अनुभूयते, अतः एतादृश श्रुतिकटुत्वम् अनुभूयते। कृतार्थत्वं एतादृशपदानां तत्र दोषोऽयं विद्यते। द्वितीय च्युत संस्कृति व्याकरण लक्षणहीनम्। दोषोऽयं यत्र व्याकरण दृष्ट्या यदि कश्चित् पदस्य हीनत्वं वर्तते तदा दोषोऽयं। दीनं त्वाम अनुनाथते कुचयुगं पत्रावृतं मा कृथा। यत्र पदः व्याकरण नियमानुकूलं न भवति यतो हि अनुनाथ ते अत्र याचनार्थे इति आत्मनेपद प्रयोगं व्याकरण नियम विरुद्धं। यतो हि अनुनाथति इति प्रयुक्तं नाथ परस्मैपदी धातुवशात्। अतः व्याकरण नियमानुकूलं यदि न भवेत् तर्हि च्युत संस्कृति दोषः वर्तते। अप्रयुक्त दोषः कविभिर्नादृतं। कविभिः अनादरणीय पदः यदि वर्तते तस्य पदस्य प्रयोगः यद्यपि आम्नातं तथापि काव्यप्रयोगे न प्रयोज्यते कविभिः। आम्नातं तु कश्चित् एतादृशी स्थितिः वर्तते यदा कविभिः अनादृतं काव्यप्रयोगे यस्य प्रयोगं न क्रियते तथापि यदि प्रयोगं क्रियते केनापि तदा दोषोऽयं वर्तते। यथा उदाहरणे यथायं दारुणाचार सर्वदैव विभाव्यते तथा मन्ये देवतो अस्य पिशाचो राक्षसो अथवा। अत्र देवतोः पदः पुंस्यां नातो देवतानि पुंसि वा इति सूत्रेण, किन्तु कविभिः पुल्लिंगे न प्रयुज्यते, सदैव नपुंसकलिंगे एव वर्तते। अतः अत्र कविभिः पुल्लिंगे न प्रयुज्यते, अतः अप्रयुक्त दोषः वर्तते। अनेनैव अग्रे असमर्थ दोषः। पदस्य यस्यार्थे पठ्यते तत्र तस्य शक्ति न भवति। यदि कश्चित् पदस्य यस्य अर्थे तस्य पठनं भवति किन्तु तदा तस्य शक्ति न भवति। अन्यस्य उपसंधानं विना, अन्यस्य सहयोगेन विना यदि विशेष स्थले अर्थावबोधने सामर्थ्यहीनः वर्तते तर्हि शक्तिहीनः भवेत् इति पदे दोषोऽयम्। अर्थात् शक्तिहीनः पदः यदि वर्तते तर्हि दोषोऽयं वर्तते। यथा सुरस्रोतस्विनी मेष हन्ति सम्प्रति सादरम्। अत्र हन्ति इति पदः अस्मिन् पदे गमनार्थस्य अभावात् दोषोऽयं। हन्ति इति पदे गमनार्थस्य अभावो वर्तते, अतः दोषो वर्तते। अपरे च निहितार्थदोषः। ये पदः उभयार्थकः सति, अर्थात द्व्यार्थक पदः यदि सति तर्हि अप्रसिद्धार्थे प्रयुज्यते। कश्चित् पदस्य यदि अर्थः प्रसिद्धः नास्ति तथैव तस्य प्रयोगं यदि क्रियते प्रसिद्धरूपेण तर्हि प्रयोगं न कृत्वा अप्रसिद्धरूपेण यदि तस्य प्रयोगं क्रियते कविभिः तत्र निहितार्थदोषः वर्तते। यथा उदाहरणे यावक रसार्द्रपाद प्रहार शोणित कचेन दयितेन मुग्धा साध्व सतरला विलोक्य परिचुंबिता सहसा। अत्र शोणित पदस्य प्रसिद्धार्थे रक्ते सति। शोणित पदस्य प्रसिद्ध अर्थः रक्त इत्यत्र, किन्तु अप्रसिद्धार्थे अत्र उज्ज्वलीकृतर्थरूपार्थे प्रयोगम्। तथापि उज्ज्वली अर्थः शोणित पदस्य अप्रसिद्ध वर्तते, तथापि तस्य प्रयोगं यदि कृतं तर्हि दोषोऽयं निहितार्थः। अपरे अनुचितार्थं यथा रणाश्वमेधे पशुताम् उपागतां। ज्ञानकाण्डिनः मुक्तिरूपगतिं याज्ञिकाः प्रयत्नपूर्वकं यां गतिं प्राप्नुवन्ति तां यशस्विनः वीरा सहसा सद्यैव अश्वमेधयज्ञे पशुसदृशं मृत्वा प्राप्नुवन्ति। अत्र पशुपदं कातरतारूपेण वर्तते, तथापि वीराः तु रणक्षेत्रे शौर्यवशात् एव स्वप्राणान् त्यजन्ति, किन्तु अत्र
पशुपदम कातरता अभिव्यनक्ति इति अनुचितार्थत्वं वर्तते। अतः अनुचितार्थ दोषः वर्तते। अग्रे निरर्थकं केवलं यत्र पादपूर्तिमात्रं प्रयोजनं भवति तर्हि पदस्य तत्र दोषोऽयं विद्यते। यथा उदाहरणे उत्फुल्लकमलकेसरपरागगौरधुते मम हि गौरी, अत्र हि पदस्य प्रयोगं पादपूर्तिमात्रेणैव निरर्थकम्। अर्थात अत्र ही पदस्य प्रयोगं केवलं पादपूर्तिमात्रेणैव छन्दपूर्तिमाध्यमेनैव अस्य प्रयोगं तर्हि निरर्थकं ही पदस्य निरर्थकत्वं दृश्यते। अतः दोषोऽयं मन्यते कविभिः। अग्रे अवाचकत्वं यदा पदस्य वाचकत्वं नाभिप्रेते, वाचकत्वं नाभिप्रेते सति प्रयोगं भवति यत्र तदा दोषोऽयं विद्यते। अर्थात वाचकत्वस्य अभिप्रेतं न सति तर्हि तस्य प्रयोगं यदि भवति तदा दोषोऽयं विद्यते। अनेनैव उदाहरणे कथितं सम्भूतां भोजशोभां विदधत अभिनवो दण्डपादो भवान्याः। अत्र ददति इति अर्थे विदधति इति प्रयोगम् अवाचकत्वं। ददति इति प्रयोगेन कार्यं चलति, तथापि विदधदिति प्रयोगं तर्हि वि उपसर्गेण यदि प्रयोगं क्रियते तर्हि अवाचकत्वम्। अनेनैव त्रिधा अश्लीलत्वम्। अत्र अश्लीलत्वस्य प्रकारत्रयं वर्तते। यत्र व्रीडा लज्जा इति, जुगुप्सा घृणा इति, अमङ्गलम् अमङ्गल इति। अनेनैव यत्र पदप्रयोगे अश्लीलस्य अभावो वर्तते प्रकारत्रयम्। अर्थात एतादृशानां पदानां प्रयोगः यत्र व्रीडा भवति, जुगुप्सा भवति, अमङ्गलभावः भवति। अनेनैव उदाहरणे प्रथमं व्रीडा साधनं सुमहद्यस्य यन्नास्यस्य विलोक्यते। अनेनैव जुगुप्सा मुग्धा कुड्मलितानेन ददति वायुं स्थिता यत्र सा। अत्र साधनं तु व्रीडा, वायुम् इति जुगुप्सा, मद उपवन विभिन्नो मत्प्रियाया विनाशात्। अत्र विनाशात् इति अमङ्गलम्। अत्र साधन वायु विनाशपदः व्रीडा जुगुप्सा अमङ्गलार्थ व्यञ्जकाः त्रिविध अश्लीलोदाहरणानि प्रस्तुतानि। यतोहि साधनम् अत्र व्रीडा लज्जा, साधन इत्यर्थ पुरुषलिङ्गस्य उपादानं कृतं। वायु अत्र जुगुप्सा घृणा यथा अपानवायु इत्यर्थ। अनेन विनाशपद इति अमङ्गलार्थम्। अनेन प्रकारेण त्रिविध अश्लील उदाहरणानि प्रस्तुतानि। अपरे च संदिग्धत्वम् अपरदोषः वर्तते। यत्र द्व्यार्थक पदः वर्तते किन्तु पदस्य प्रयोगेन कस्यार्थस्य योजनं भवेत् इति संदेहेन दोषोऽयं वर्तते। कश्चित् पदस्य अर्थः द्विप्रकारकः भवति, तथापि कश्चित् अर्थस्य प्रयोगः कस्य अर्थे इति योजनं न भवेत्, अथवा संदेहेन अस्य अर्थस्य प्रयोजनं केन प्रकारेण प्रथमार्थरूपेण वा द्वितीयार्थरूपेण इति निश्चितं नास्ति, संदेहो भवति, तदा संदेहेन दोषोऽयं वर्तते। यथा आसी परंपरां वन्द्यां कर्णे कृत्वा कृपां कुरु। अत्र एकः पदः वन्द्याम् इति। वन्द्यां पदस्य अर्थद्वयं वर्तते। हठात् गृहीता वन्द्या रमणी नारी, बलात् यदि कश्चित् नार्याः ग्रहणं हठात् गृहीता इति वन्द्या। वन्दी पदस्य सप्तम्यन्तपदप्रयोगेन स्त्रीलिङ्गे वन्द्यां पदः भवति। एकस्मिन् अर्थे तु वन्द्यां सप्तम्यन्तपदप्रयोगेन, यस्य अर्थः हठात् गृहीता वन्द्या। किन्तु अपरे द्वितीय अर्थे द्वितीय विभक्ते एकवचने
द्वितीया विभक्ते एकवचने वन्द्याम् इति स्त्रीलिंगे। वन्दी पदस्य द्वितीया विभक्ते एकवचने वन्द्याम् इति प्रयोगं क्रियते। द्वितीया वा सप्तमी। अत्र संदेहः वर्तते यद् वन्द्यां पदस्य प्रयोगं द्वितीया विभक्ते वा सप्तम्यन्त पदप्रयोगं कथम् इति निश्चितं नास्ति। अनेन प्रकारेण संदिग्धत्वं दोषो वर्तते यदा संदेहः जायते। अनेनैव अप्रतीतम् अस्य दोषस्य स्वरूपं यस्य पदस्य प्रसिद्धि केवलं शास्त्रैव वर्तते। अर्थात शास्त्रे तु कश्चित् पदस्य प्रसिद्धि वर्तते किंतु लोकव्यवहारे तस्य प्रसिद्धि नास्ति। अतः कभी भी तस्य प्रयोगं न क्रियते यदि लोकव्यवहारे प्रसिद्धि नास्ति। तथापि यदि कश्चित् कविना तस्य प्रयोगं क्रियते, शास्त्रैव प्रसिद्धि वर्तते तथापि लोकव्यवहारे प्रसिद्धि नास्ति, तथापि तस्य प्रयोगं यदि क्रियते तर्हि अप्रतीतं दोषो अयं वर्तते। यतो हि कश्चित् शास्त्रविशेषस्य पारिभाषिकपदस्य प्रयोगम् अर्थात शास्त्रविशेषे तस्य पदस्य स्वरूपं पारिभाषिकरूपेण यदि वर्तते किंतु तस्य प्रयोगं साधारणरूपेण क्रियते तदा अप्रतीतत्वं वर्तते। यथा उदाहरणे सम्यक् ज्ञान महाज्योति दलिताशया शयता जुषः। सम्यक् ज्ञान महाज्योति दलिताशया शयता जुषः। अत्र आशय शब्द वासना कर्म संस्कार जन्य वाचक रूपेण योग शास्त्रे प्रयुज्यते। योग शास्त्रे आशय शब्दस्य अर्थः वासना इति कर्मजन्य संस्कार इत्यर्थे प्रचलितः भवति। किंतु लोकव्यवहारे आशय पदप्रयोगम् अप्रतीतत्वदोषः वर्तते। यथा हि लोके आशय पदस्य अर्थः इति आशयः इति अर्थः इति प्रसिद्ध वर्तते, न तो वासनाजन्य संस्कारे। अतः अप्रतीतत्वं दोषो वर्तते। अपरे च ग्राम्य दोषः। यदा ये पदः केवलं लोके एव प्रयुज्यते, लोकव्यवहारे लोकप्रसिद्धि यस्य पदस्य भवति तदा केवलं लोके एव प्रयुज्यते किंतु शास्त्रे तस्य प्रयोगं न क्रियते। तथापि केनापि यदि प्रयोगं क्रियते तर्हि दोषो वर्तते। अतः ग्राम्यत्व दोषः वा ग्राम्य दोषः। यथा तपनीयं शिलाशोभा कटिश्च हरते मनः। एकस्मिन् श्लोके अत्र कटिपदः ग्राम्यपदः वर्तते। अतः कटिपदस्य प्रयोगं कवि भी नादृते, तथापि यदि केनापि कृतं तर्हि ग्राम्यदोषः इति वर्तते। अनेनैव अपरे च न्यायार्थम् इति रूढि प्रयोजना अभावे। यत्र न रूढि वर्तते न प्रयोजना वर्तते लक्षणायाः भेदाः, तथापि कवि स्वयमेव स्वकल्पनावशात् यदि कवि रूढिं विना प्रयोजन विना कस्य शब्दस्य पदस्य प्रयोगं करोति लक्षणा हेत्वा अभावे, अर्थात तत्र लक्षणायाः हेतु नास्ति, तस्य अभावे सति स्वेच्छया लक्षणापद प्रयोगं यदि करोति कोऽपि कवि तर्हि तत्र अयं दोषो वर्तते, न्यायार्थदोषम्। अतः रूढि प्रयोजन विना यदि स्वकल्पनावशात् एव कवि कस्य पदस्य प्रयोगं करोति लक्षणा हेतुं विना तदा अयं दोषः। यथा उदाहरणे करोति ते मुखं तन्वी चपेटापातनातिथिम्। अत्र चपेटापातनेन निर्जितत्वं दोषो अयम्। अतः विना रूढि प्रयोजनं तस्य प्रयोगं चपेटापातनेन इति पदस्य प्रयोगम् अत्र न रूढि वर्तते न प्रयोजनं वर्तते। अतः लक्षणायाः कोऽपि हेतु नास्ति, तथापि तस्य प्रयोगं कृतं तर्हि न्यायार्थदोषो वर्तते। अनेनैव एतादृशाः तु पददोषाः समासगतदोषाः वर्तन्ते 13, किन्तु त्रिदोषाः केवलं समासगतदोषाः वर्तन्ते,
आचार्य ममटानुसारेण तेषां विवेचनं कृतं तर्हि 14 दोषे क्लिष्टत्वं समासगतदोषे एव वर्तते, न तु पददोषे। तस्य अभिप्रायं किं? यया अर्थप्रतीति, यतो हि काव्ये अर्थप्रतीति सामान्यरूपेण भवेत् इति तु शोभनं वर्तते, किन्तु यदि कवि भी स्वप्रतिभावशात् क्लिष्टपदस्य प्रयोगं यदि क्रियते तर्हि तस्य अर्थप्रतीति कष्टमया अनुभूयते, तर्हि अर्थप्रतीति व्यवधानेन भवति, काचित् बाधा वर्तते अर्थप्रयोगे अर्थं करणेन, तर्हि तु साक्षात् तत्र अर्थस्य प्रतीति न भवति, तर्हि दोषोऽयं वर्तते। यथा उदाहरणे अत्रिलोचन संभूत ज्योतिरुद्गम भासिभिः अत्र मुनिलोचनाभ्याम उत्पन्न चंद्र ज्योत्स्नायाः कुमदवीक्षण इति अर्थोपत्ति अति व्यवधानेन संभवति इति दोषोऽयं वर्तते। अनेनैव अविमृष्ट विधेयांश दोषः वर्तते, यत्र विधेयांशस्य विचारं नैव क्रियते, अर्थात विधेयांशस्य विचारं यत्र न भवति अथवा प्राधान्य निर्देशं न भवेत् इति दोषोऽयं वर्तते। प्राधान्य निर्देशं न भवेत्, यथा उदाहरणे न्यासीकृतां स्थानविदां स्मरेण द्वितीय मोर्वीमिव कार्मुकस्य। अत्र मोर्वी पदे द्वितीयत्व मात्रोत्प्रेक्षा कारणेन स विधेय। मोर्वी पदे द्वितीयत्व मात्रोत्प्रेक्षा कारणेन स विधेय, किंतु तस्य समासे स्थितत्वं नोचितम्, अतः दोषोऽयं वर्तते। अनेनैव विरुद्धमतिकृत दोषः वर्तते, यदा अर्थाभिव्यक्ति मतिविरुद्धं प्रतीयते। कवि भी प्रयोगं क्रियते किंतु मतिना विरुद्धं वर्तते अर्थाभिव्यक्ति। यस्य अर्थस्य अभिव्यक्ति मतिविरुद्धं यदि भवति तर्हि अनिष्टार्थस्य प्रतीति भवति। यथा कान्ताकान्तस्य सहसा विदधीत, कान्ताकान्तस्य सहसा विदधाति गलगृहम्। अत्र गलगृहम् इति पदस्य अर्थप्रतीति अर्थाभिव्यक्ति मतिविरुद्धं, यतो हि अस्य पदस्य स्थाने कंठगृहं भवेत्। कंठगृहं पदस्य प्रयोगम् उचितं वर्तते, न तु गलगृहं। गलगृहं तु पाशबद्धम् इति वर्तते। अनेनैव एतादृशस्य पदस्य प्रयोगं यदि क्रियते तत् विरुद्धमतिकृतदोषो वर्तते। अनेन प्रकारेण आचार्य ममटानुसारेण पददोषानां समस्त पददोषानां विवेचनं काव्यप्रकाशस्य सप्तमोल्लासे कृतम् इति अलम्।